जिन्हें प्रभु श्री राम का वरदान है, गदाधारी जिनकी शान है, बजरंगी के नाम से जिनकी पहचान है, संकट मोचन वो वीर हनुमान है। जय प्रभु श्री राम, जय महावीर हनुमान। आप सभी प्यारे भक्तों को जय श्री सीताराम, जय श्री राधे श्याम। प्यारे भक्तों, परम दिव्य शक्ति पर प्रतिदिन आपको एक सहस्त्र मंत्र बताया जाता है। मंत्र एक ऐसा सरल माध्यम है जिससे आप प्रभु की सहज ही स्तुति कर उनका दिव्य आशीर्वाद प्राप्त करते हैं। आज मंगलवार के दिन आप जी को परम दिव्य शक्ति पर महावीर हनुमान जी का एक ऐसा शक्तिशाली मंत्र बताया जाएगा। यह मंत्र भगवान वाल्मीकि जी की श्री रामायण के सुंदरकांड पाठ में संकलित है। यह मंत्र इतना शक्तिशाली मंत्र है कि यह जीवन के पथ पर आपका मार्गदर्शन कर आपको सफलता प्राप्ति करवाएगा। जब लंका में महावीर हनुमान जी सीता मैया जी को ढूंढ नहीं पा रहे थे, तब उन्होंने इसी दिव्य मंत्र के जाप से देवी देवताओं को नमस्कार किया और फिर उन्हीं के आशीर्वाद से सीता मैया जी से भेंट की। यह मंत्र आपके सभी प्रयासों को सफलता प्रदान करेगा, सही समय पर सही विचार मन में उबारेगा। दिव्यताएं उसके लिए लाभदायक होंगी जो इस मंत्र का जाप करेगा। इस मंत्र के जाप से आप जी को प्रभु श्री राम जी का, लक्ष्मण जी का, सीता मैया जी का और महावीर हनुमान जी का आशीर्वाद प्राप्त होगा और आपको जीवन में कभी भी असफलता का मुख नहीं देखना पड़ेगा। प्यारे भक्तों, सच्चे मन के साथ इस मंत्र के जाप अथवा श्रवण से आपको जीवन के पथ पर दिव्य आशीर्वाद प्राप्त होगा, जिससे आप सहज ही अपने लक्ष्य को प्राप्त कर सकेंगे। इस मंत्र में महावीर हनुमान जी कह रहे हैं, प्रभु श्री राम जी को और लक्ष्मण जी को नमस्कार है, जनक की प्रिय पुत्री सीता मैया जी को नमस्कार है, देवताओं के समूह शिव जी, इंद्रदेव, यम, पवन देव, चंद्रदेव, सूर्य भगवान जी को नमस्कार है। तो आइए भक्तों, इस दिव्य मंत्र का जाप शुरू करते हैं। मंत्र जाप का पूर्ण फल लेने के लिए आखिर तक हमारे साथ मंत्र श्रवण कीजिए। महावीर हनुमान जी कल्याण करेंगे। ओम नमोस्तु रामाय स लक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोस्तु रुद्रेन्द्रयम् अनिलेभ्यो नमोस्तु चन्द्रार्कमरुद्गणेभ्यः। ओम नमोस्तु रामाय स लक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोस्तु रुद्रेन्द्रयम् अनिलेभ्यो नमोस्तु चन्द्रार्कमरुद्गणेभ्यः। ओम नमोस्तु रामाय स लक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोस्तु रुद्रेन्द्रयम् अनिलेभ्यो नमोस्तु चन्द्रार्कमरुद्गणेभ्यः। ओम नमोस्तु रामाय स लक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोस्तु रुद्रेन्द्रयम् अनिलेभ्यो नमोस्तु चन्द्रार्कमरुद्गणेभ्यः। ओम नमोस्तु रामाय स लक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोस्तु रुद्रेन्द्रयम् अनिलेभ्यो नमोस्तु चन्द्रार्कमरुद्गणेभ्यः। ओम नमोस्तु रामाय स लक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोस्तु रुद्रेन्द्रयम् अनिलेभ्यो नमोस्तु चन्द्रार्कमरुद्गणेभ्यः। ओम नमोस्तु रामाय स लक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोस्तु रुद्रेन्द्रयम्
नमस्तु चन्द्रार्कमरुद्गणेभ्यः। ॐ नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै। नमोऽस्तु रुद्रेन्द्रयम् अनिलेभ्यो नमस्तु चन्द्रार्कमरुद्गणेभ्यः। ॐ नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै। नमोऽस्तु रुद्रेन्द्रयम् अनिलेभ्यो नमस्तु चन्द्रार्कमरुद्गणेभ्यः। ॐ नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै। नमोऽस्तु रुद्रेन्द्रयम् अनिलेभ्यो नमस्तु चन्द्रार्कमरुद्गणेभ्यः। ॐ नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै। नमोऽस्तु रुद्रेन्द्रयम् अनिलेभ्यो नमस्तु चन्द्रार्कमरुद्गणेभ्यः। ॐ नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै। नमोऽस्तु रुद्रेन्द्रयम् अनिलेभ्यो नमस्तु चन्द्रार्कमरुद्गणेभ्यः। ॐ नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै। नमोऽस्तु रुद्रेन्द्रयम् अनिलेभ्यो नमस्तु चन्द्रार्कमरुद्गणेभ्यः। ॐ नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै। नमोऽस्तु रुद्रेन्द्रयम् अनिलेभ्यो नमस्तु चन्द्रार्कमरुद्गणेभ्यः। ॐ नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै। नमोऽस्तु रुद्रेन्द्रयम् अनिलेभ्यो नमस्तु चन्द्रार्कमरुद्गणेभ्यः। ॐ नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै। नमोऽस्तु रुद्रेन्द्रयम् अनिलेभ्यो नमस्तु चन्द्रार्कमरुद्गणेभ्यः। ॐ नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै। नमोऽस्तु रुद्रेन्द्रयम् अनिलेभ्यो नमस्तु चन्द्रार्कमरुद्गणेभ्यः। ॐ नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै। नमोऽस्तु रुद्रेन्द्रयम् अनिलेभ्यो नमस्तु चन्द्रार्कमरुद्गणेभ्यः। ॐ नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै। नमोऽस्तु रुद्रेन्द्रयम् अनिलेभ्यो नमस्तु चन्द्रार्कमरुद्गणेभ्यः। ॐ नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै। नमोऽस्तु रुद्रेन्द्रयम् अनिलेभ्यो नमस्तु चन्द्रार्कमरुद्गणेभ्यः। ॐ नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै। नमोऽस्तु रुद्रेन्द्रयम् अनिलेभ्यो नमस्तु चन्द्रार्कमरुद्गणेभ्यः। ॐ नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै। नमोऽस्तु रुद्रेन्द्रयम् अनिलेभ्यो नमस्तु चन्द्रार्कमरुद्गणेभ्यः। ॐ नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै। नमोऽस्तु रुद्रेन्द्रयम् अनिलेभ्यो नमस्तु चन्द्रार्कमरुद्गणेभ्यः।
ॐ नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रियम् अनिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः ॐ नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रियम् अनिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः ॐ नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रियम् अनिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः ॐ नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रियम् अनिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः ॐ नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रियम् अनिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः ॐ नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रियम् अनिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः ॐ नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रियम् अनिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः ॐ नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रियम् अनिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः ॐ नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रियम् अनिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः ॐ नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रियम् अनिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः ॐ नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रियम् अनिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः ॐ नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रियम् अनिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः ॐ नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रियम् अनिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः ॐ नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रियम् अनिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः ॐ नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रियम् अनिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः ॐ नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रियम् अनिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः ॐ
नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रयम् अनिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः ॐ नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रयम् अनिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः ॐ नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रयम् अनिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः ॐ नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रयम् अनिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः ॐ नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रयम् अनिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः ॐ नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रयम् अनिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः ॐ नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रयम् अनिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः ॐ नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रयम् अनिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः ॐ नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रयम् अनिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः ॐ नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रयम् अनिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः ॐ नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रयम् अनिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः ॐ नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रयम् अनिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः ॐ नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रयम् अनिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः ॐ नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रयम् अनिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः ॐ नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रयम् अनिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः ॐ नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रयम् अनिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः ॐ नमोऽस्तु रामाय सलक्ष्मणाय
देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रियम् अनिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः ॐ नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रियम् अनिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः ॐ नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रियम् अनिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः ॐ नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रियम् अनिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः ॐ नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रियम् अनिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः ॐ नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रियम् अनिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः ॐ नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रियम् अनिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः ॐ नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रियम् अनिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः ॐ नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रियम् अनिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः ॐ नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रियम् अनिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः ॐ नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रियम् अनिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः ॐ नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रियम् अनिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः ॐ नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रियम् अनिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः ॐ नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रियम् अनिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः ॐ नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रियम् अनिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः ॐ नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रियम् अनिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः ॐ नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै
नमोऽस्तु रुद्रेन्द्रियम् अनिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः। ॐ नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै। नमोऽस्तु रुद्रेन्द्रियम् अनिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः। ॐ नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै। नमोऽस्तु रुद्रेन्द्रियम् अनिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः। ॐ नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै। नमोऽस्तु रुद्रेन्द्रियम् अनिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः। ॐ नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै। नमोऽस्तु रुद्रेन्द्रियम् अनिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः। ॐ नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै। नमोऽस्तु रुद्रेन्द्रियम् अनिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः। ॐ नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै। नमोऽस्तु रुद्रेन्द्रियम् अनिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः। ॐ नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै। नमोऽस्तु रुद्रेन्द्रियम् अनिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः। ॐ नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै। नमोऽस्तु रुद्रेन्द्रियम् अनिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः। ॐ नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै। नमोऽस्तु रुद्रेन्द्रियम् अनिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः। ॐ नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै। नमोऽस्तु रुद्रेन्द्रियम् अनिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः। ॐ नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै। नमोऽस्तु रुद्रेन्द्रियम् अनिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः। ॐ नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै। नमोऽस्तु रुद्रेन्द्रियम् अनिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः। ॐ नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै। नमोऽस्तु रुद्रेन्द्रियम् अनिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः। ॐ नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै। नमोऽस्तु रुद्रेन्द्रियम् अनिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः। ॐ नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै। नमोऽस्तु रुद्रेन्द्रियम् अनिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः। ॐ नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै। नमोऽस्तु रुद्रेन्द्रियम् अनिलेभ्यो
नमस्तु चन्द्रार्कमरुद्गणेभ्यः। ॐ नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै। नमोऽस्तु रुद्रेन्द्रयम् अनिलेभ्यो नमस्तु चन्द्रार्कमरुद्गणेभ्यः। ॐ नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै। नमोऽस्तु रुद्रेन्द्रयम् अनिलेभ्यो नमस्तु चन्द्रार्कमरुद्गणेभ्यः। ॐ नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै। नमोऽस्तु रुद्रेन्द्रयम् अनिलेभ्यो नमस्तु चन्द्रार्कमरुद्गणेभ्यः। ॐ नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै। नमोऽस्तु रुद्रेन्द्रयम् अनिलेभ्यो नमस्तु चन्द्रार्कमरुद्गणेभ्यः। ॐ नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै। नमोऽस्तु रुद्रेन्द्रयम् अनिलेभ्यो नमस्तु चन्द्रार्कमरुद्गणेभ्यः। ॐ नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै। नमोऽस्तु रुद्रेन्द्रयम् अनिलेभ्यो नमस्तु चन्द्रार्कमरुद्गणेभ्यः। ॐ नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै। नमोऽस्तु रुद्रेन्द्रयम् अनिलेभ्यो नमस्तु चन्द्रार्कमरुद्गणेभ्यः। ॐ नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै। नमोऽस्तु रुद्रेन्द्रयम् अनिलेभ्यो नमस्तु चन्द्रार्कमरुद्गणेभ्यः। ॐ नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै। नमोऽस्तु रुद्रेन्द्रयम् अनिलेभ्यो नमस्तु चन्द्रार्कमरुद्गणेभ्यः। ॐ नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै। नमोऽस्तु रुद्रेन्द्रयम् अनिलेभ्यो नमस्तु चन्द्रार्कमरुद्गणेभ्यः। ॐ नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै। नमोऽस्तु रुद्रेन्द्रयम् अनिलेभ्यो नमस्तु चन्द्रार्कमरुद्गणेभ्यः। ॐ नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै। नमोऽस्तु रुद्रेन्द्रयम् अनिलेभ्यो नमस्तु चन्द्रार्कमरुद्गणेभ्यः। ॐ नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै। नमोऽस्तु रुद्रेन्द्रयम् अनिलेभ्यो नमस्तु चन्द्रार्कमरुद्गणेभ्यः। ॐ नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै। नमोऽस्तु रुद्रेन्द्रयम् अनिलेभ्यो नमस्तु चन्द्रार्कमरुद्गणेभ्यः। ॐ नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै। नमोऽस्तु रुद्रेन्द्रयम् अनिलेभ्यो नमस्तु चन्द्रार्कमरुद्गणेभ्यः। ॐ नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै। नमोऽस्तु रुद्रेन्द्रयम् अनिलेभ्यो नमस्तु चन्द्रार्कमरुद्गणेभ्यः।
ॐ नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रियम् अनिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः ॐ नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रियम् अनिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः ॐ नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रियम् अनिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः ॐ नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रियम् अनिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः ॐ नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रियम् अनिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः ॐ नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रियम् अनिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः ॐ नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रियम् अनिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः ॐ नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रियम् अनिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः ॐ नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रियम् अनिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः ॐ नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रियम् अनिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः ॐ नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रियम् अनिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः ॐ नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रियम् अनिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः ॐ नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रियम् अनिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः ॐ नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रियम् अनिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः ॐ नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रियम् अनिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः ॐ नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रियम् अनिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः ॐ नमोऽस्तु रामाय
रामाय स लक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रयम् अनिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः। ॐ नमोऽस्तु रामाय स लक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रयम् अनिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः। ॐ नमोऽस्तु रामाय स लक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रयम् अनिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः। ॐ नमोऽस्तु रामाय स लक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रयम् अनिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः। ॐ नमोऽस्तु रामाय स लक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रयम् अनिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः। ॐ नमोऽस्तु रामाय स लक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रयम् अनिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः। ॐ नमोऽस्तु रामाय स लक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रयम् अनिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः। ॐ नमोऽस्तु रामाय स लक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रयम् अनिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः। ॐ नमोऽस्तु रामाय स लक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रयम् अनिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः। ॐ नमोऽस्तु रामाय स लक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रयम् अनिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः। ॐ नमोऽस्तु रामाय स लक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रयम् अनिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः। ॐ नमोऽस्तु रामाय स लक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रयम् अनिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः। ॐ नमोऽस्तु रामाय स लक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रयम् अनिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः। ॐ नमोऽस्तु रामाय स लक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रयम् अनिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः। ॐ नमोऽस्तु रामाय स लक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रयम् अनिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः। ॐ नमोऽस्तु रामाय स लक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रयम् अनिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः। ॐ नमोऽस्तु रामाय स लक्ष्मणाय
देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रयम् अनिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः ॐ नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रयम् अनिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः